ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं
वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये। ॐ राजराजेश्वरीं लक्ष्मीं वरदां मणिमालिनीं देवीं देवप्रियां कीर्तिं वन्दे काम्यार्थसिद्धये।